नमस्कारः। ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहं श्यामदेवमिश्रः। ज्योतिषशास्त्राधारिते षोडशे पत्रे 40 पाठ्यांशे लघुपाराशरी इत्याख्यस्य ग्रन्थस्य अध्ययनकाले भवतां समेषां स्वागतम्। मित्राणि, ज्योतिंषि ग्रहनक्षत्राणि अधिकृत्य कृतं यच्छास्त्रं तज्ज्योतिषमिति। अर्थात यस्मिन् शास्त्रे ग्रहाणां गति स्थिति प्रभाव विषयकम् अध्ययनं क्रियते तदेव ज्योतिषशास्त्रमिति नाम्ना अभिधीयते। शास्त्रमिदं सिद्धान्त संहिता होरा इति स्कन्धत्रयात्मकम्। तत्र खगोलीयपिण्डानां गत्योः अध्ययनं यस्मिन् स्कन्धे क्रियते सः गणितस्कन्धः। यस्मिन् स्कन्धे समष्टिगत ग्रहप्रभावस्य अध्ययनं क्रियते सः संहितास्कन्धः। एवं यस्मिन् वैयक्तिकप्रभावस्य अध्ययनं क्रियते सः जातकम् इति स्कन्धः। होरास्कन्धस्य फलितस्कन्धस्य वा आचार्येषु अग्रगण्यो विद्यते महर्षिपराशरः। तेन प्रणीतः बृहत्पाराशरहोराशास्त्रम् अतिप्राचीनः सर्वमान्यः सर्वत्र समादृतः ग्रन्थः वर्तते। कालान्तरेण तस्यैव ग्रन्थस्य सारं समुद्धृत्य उडुदायप्रदीप इत्याख्यः लघुपाराशरी इति अपरनामधेयः कश्चन लघुः किन्तु गहनार्थपूर्णः ग्रन्थः प्रणीतः। ग्रन्थोऽयं लघ्वाकारत्वात् छात्रेषु, गभीरार्थत्वात् विद्वत्सु एवं अमोघफलितार्थवत्वात् ज्योतिर्वित्सु अतिसमादृतो भवत्। लघुपाराशरी पाराशरी होरा वा इति अपरसंज्ञया व्यवहृतेऽस्मिन् ग्रन्थे विंशोत्तरीदशामाश्रित्य ग्रहयोगचफलानि निरूपितानि वर्तन्ते। अयं विशिष्टनियमप्रतिपादकः पञ्चाध्यायसमन्वितः ग्रन्थः अस्ति। तत्रादौ प्रथमे संज्ञाध्याये 13 श्लोकाः वर्तन्ते। एतेषु श्लोकेषु बहवः प्रश्नाः समाधास्यन्ते, यथा केन्द्र त्रिकोण त्रिषडायानामाधिपत्यात् ग्रहाणां शुभाशुभत्वं कथं निर्धार्यते, व्ययद्वितीयेषयोः साहचर्यत्वात् स्थानान्तरानुगुण्यवशाच्च शुभाशुभत्वं कथं निर्णीयते, एवं रन्ध्रेशमारकेशयोः शुभाशुभत्वं कथं निर्धार्यते। इत्थं पाठ्यांशेऽस्मिन् संज्ञाध्यायोक्ताः प्रायः समेऽपि विषयाः विशदतया विविच्यन्ते। तर्हि सम्प्रति पाठं पठामः। मङ्गलाचरणम्। सतामयमाचारः यत् अशेषनिर्विघ्नपरिसमाप्तये मङ्गलं विधीयते, तामेव परम्परां परिपालयन् अत्रापि ग्रन्थकारः मातुः सरस्वत्याः नमस्कारात्मकमङ्गलमाचरति। वस्तुतः सकलमिदं जगत् ग्रहाधीनं यत् ब्रह्मणा स्वशक्त्या निर्मीयते। अतः तां ब्राह्मीं शक्तिं पराम्बां सरस्वतीम् आदौ नौति ग्रन्थकारः। तथा हि सिद्धान्तमौपनिषदं शुद्धान्तं परमेष्ठिनः शोणाधरं महः किञ्चिद् वीणाधरमुपास्महे इति। उपनिषद्भिः सिद्धम् अर्थात् प्रतिपादितम् अथवा उपनिषदां सिद्धान्तरूपं, परमेष्ठिनः ब्रह्मणः शुद्धान्तं सत्वम् अथवा शुद्धम् अन्तःपुरम् अन्तः हृदयं, तत्र हृदयस्थले विराजमाना तद्रूपं किञ्चिद् महः किमपि विशिष्टम् आदिशक्तिभूतं पराम्बां वीणाधरं, वीणां धरति या सा तद्रूपं ब्रह्मसत्त्वं। शोणाधरं रक्ताधरं, रक्तम् अधरं यस्याः सा तां सरस्वतीम् उपास्महे, वयं पूजयामः। इत्थं सा सरस्वती अस्माभिरुपास्या या जगदुत्पादकस्य सर्वज्ञस्य ब्रह्मणः आदिशक्तिरूपा वेदस्वरूपा च विद्यते। अत्र वीणा सकलशास्त्रस्य विद्या अविद्ययोः प्रतीकस्वरूपा एवं शोणाधरं प्रसन्नतायाः मृदुलतायाश्च द्योतकं वर्तते। इत्थं देव्याः समर्चनं ग्रन्थग्रथने, काव्यकलने, शास्त्रप्रवर्तने च निर्विघ्नरूपेण सारल्यं सरसत्वं पाटवञ्च प्रयच्छति। ग्रन्थकृन्निवेदनम्। अग्रे ग्रन्थकारः ग्रन्थस्य उपजीव्यत्वं निगदन् ग्रन्थप्रयोजनं निवेदयति। सोऽवदत् यत् वयं पाराशरीं होरामनुसृत्य यथामतिः उडुदायप्रदीपाख्यं कुर्मो दैवविदां मुदे इति। तदनु ग्रन्थस्य प्रतिपाद्यविषयम् असौ असूचयत् यत् ग्रन्थेऽस्मिन् नक्षत्रदशामाश्रित्य फलानि निरूपितानि सन्ति।
ततोऽग्रे सो निर्देशयत् यत् एतद् ग्रन्थानुसारेण फलस्य कालनिर्धारणाय दशासु अपि विंशोत्तरी दशा एव आश्रयणीया न तु अष्टोत्तरी प्रभृत्यन्याः दशाः। सो कथयत् यत् दशा विंशोत्तरी चात्र ग्राह्या नाष्टोत्तरी मता इति। अत्र अस्मिन् ग्रन्थे फलकथनाय दशा अर्थात नक्षत्राधारिता दशा अष्टोत्तरी न मता न परिपालनीया अर्थात विंशोत्तरी ग्राह्या। अनया पद्धत्या एव फलकथनाय कालः निर्धारणीयः इति भावः। अतः परम् अस्य ग्रन्थस्य सारवत्वं प्रौढत्वं च संकेतयन् ग्रन्थकारः वक्ति यत् बुधैर्भावादयः सर्वे ज्ञेयाः सामान्यशास्त्रतः एतच्छास्त्रानुसारेण संज्ञां ब्रूमो विशेषतः इति। भावादयः अर्थात लग्नादि 12, मेषादि राशि, सूर्यादि ग्रह प्रभृतयः सर्वे ज्योतिषस्य संज्ञा स्वरूप अधिप बलादि परिचयात्मकाः विषयाः बुधैः अर्थात ज्योतिषशास्त्रविद्भिः सामान्यशास्त्रतः ज्योतिषशास्त्र प्रतिपादकेभ्यः सामान्यग्रन्थेभ्यः ज्ञेयाः अवगन्तव्याः। ज्योतिषशास्त्रीयानां सामान्यसिद्धान्तानां परिभाषाणां प्रत्युत लग्नादिभावसम्बन्धि संज्ञादीनां च ज्ञानं तु इतरेभ्यः ज्योतिषग्रन्थेभ्यः क्रियत एव। एतच्छास्त्रानुसारेण अर्थात लघुपाराशरी इत्यनेन शास्त्रेण ग्रन्थेन वा विशेषतः विशिष्य ग्रन्थोक्तविषयमालक्ष्य तदनुगुणमेव संज्ञादिविषयान् ब्रूमः कथयामः इति। ग्रहदृष्टिः यद्यपि समेषु ग्रन्थेषु उपलभ्यता एव तथापि अत्र उच्यते यतोहि ग्रन्थेऽस्मिन् निरूपितानां ग्रहयोगानां ज्ञानं ग्रहदृग्ज्ञानं विना न जातु सम्भावे। पश्यन्ति सप्तमं सर्वे शनिजीवकुजादयः विशेषतश्च 13 त्रिकोणचतुरष्टमान् इति। सर्वे सूर्यादयः ग्रहाः सप्तमम् अर्थात स्वस्थानात् सप्तमभावं पूर्णदृष्ट्या पश्यन्ति। एवं शनिजीवकुजादयः शनिः गुरुः मंगलश्च स्वस्थानात् क्रमशः 13 त्रिकोण चतुरष्टमान् विशेषतः सप्तमभावमतिरिच्य पश्यन्ति। अर्थात शनिः 13 तृतीय दशमभावौ, गुरुः त्रिकोणं पंचम नवमभावौ तथैव मंगलः चतुरष्टमान् चतुर्थ अष्टमभावौ पश्यति। अत्र आदयः इति पदं शनिजीवकुजान् उज्झित्वा अन्यग्रहाणामपि श्लोकोक्त 13 भावेषु दृष्टिम् अभिव्यञ्जयति। किन्तु इयं दृष्टिः 13 भावेषु क्रमशः चरणैकात्मकेन एधते। अर्थात तृतीय दशमयोः एकचरणात्मिका, नवम पंचमयोः द्विचरणात्मिका, चतुर्थ अष्टमयोः त्रिचरणात्मिका दृष्टिः पतति इति भावः। ग्रहाणां शुभाशुभत्वं ज्योतिषग्रन्थेषु ग्रहाणां प्राकृतिकरूपेण शुभाशुभत्वं वर्ण्यत एव, किन्तु अत्र तेषां विशेष्य शुभाशुभत्वं निरूप्यते। तदिदं शुभाशुभत्वं भावविशेषस्य आधिपत्यवशादेव निर्णीयते। एतदर्थम् अत्र श्लोकद्वयं प्रदत्तमस्ति। ययोः त्रिकोणभावानां त्रिषडायभावानां केन्द्राणां च आधिपत्यवशात् ग्रहस्य शुभाशुभत्वनिर्णयः निरूपितोऽस्ति। तदत्र एकैकशः परिशील्यते। त्रिकोणत्रिषडायवशात् शुभाशुभत्वम्। आदौ त्रिकोणत्रिषडायवशात् शुभाशुभत्वं प्रस्तूयते। सर्वप्रथमम् इदमेव ज्ञेयं यत् के भावाः त्रिकोणसंज्ञकाः के च त्रिषडायाः। वस्तुतः कुण्डल्यां प्रथम पंचम नवम भावाः त्रिकोणसंज्ञकाः तथा तृतीय षष्ठ एकादश भावाः त्रिषडायसंज्ञकाः इत्युच्यन्ते। तदतिरिच्य कुण्डल्यां लग्न अर्थात् प्रथम चतुर्थ सप्तम दशम भावाः केन्द्र इति नाम्ना व्यवह्रियन्ते। तथा हि बृहज्जातके कंटककेन्द्रचतुष्टय संज्ञा सप्तम लग्न चतुर्थ खभानाम् इति। सप्तम लग्न चतुर्थ ख अर्थात् दशम भानां प्रत्येकस्मिन् भावे लग्नात् आरभ्य एकैकः राशिः तिष्ठति। तस्य राशेः अधिपः एव तद्भावाधीशः विज्ञेयः। यदि मेषराशिः लग्ने अस्ति तर्हि केन्द्रेषु क्रमशः मेष कर्क तुला मकर राशयः तथा तेनैव क्रमेण मंगल चंद्र शुक्र शनयः केन्द्रेशाः भवन्ति। तथैव त्रिषडायेषु स्थिताः राशयः मिथुन कन्या कुम्भाः एवं त्रिषडायेषाः बुध शनयः ज्ञेयाः। वृषलग्नस्य कुण्डल्यां वृष सिंह वृश्चिक कुम्भराशयः केन्द्रेषु भवेयुः। तथा शुक्र सूर्य मंगल शनिग्रहाः केन्द्रेशाः स्युः। एवञ्च कर्क कन्या मीनराशयः त्रिषट् आयेषु तथा
चंद्र बुध शनिग्रहाः त्रिषडा येषाः भवेयुः। एवमेव लग्नवशात् एतेषां भावानाम् अधिपाः विज्ञेयाः। कुण्डल्यां ये त्रिकोणेशाः ते शुभप्रदा एवं ये त्रिषडा येषाः ते अशुभप्रदाः कथ्यन्ते। तद्यथा सर्वे त्रिकोणनेतारो ग्रहाः शुभफलप्रदाः पतयस्त्रिषडायानां यदि पापफलप्रदाः इति। श्लोकेऽस्मिन् प्रथमे चरणे ग्रहाणां शुभत्वं तथा द्वितीये चरणे अशुभत्वं परिभाष्यते, यदत्र बिन्दुशः उपस्थाप्यते। कोऽपि ग्रहः यदि त्रिकोणस्य अर्थात् प्रथम पंचम नवम भावेषु अन्यतमस्य स्वामी भवति तर्हि शुभफलानि ददाति, अर्थात् त्रिकोणेशः शुभः भवति। कोऽपि ग्रहः यदि त्रिषडायेषु भावेषु अन्यतमस्य स्वामी भवति चेत् अशुभफलानि यच्छति, अर्थात् त्रिषडायेशः अशुभो भवति। वस्तुतः यदि नैसर्गिकः शुभः त्रिकोणेशः स्यात् तर्हि तु विशिष्टशुभतो भवत्येव, किञ्च स्वाभाविकः पापग्रहोऽपि यदि त्रिकोणस्य स्वामी भवति चेत् असौ शुभत्वं जनयति। एवमेव नैसर्गिकः शुभः यदि त्रिषडायेशः भवेत् तर्हि पापफलदः, किञ्च यदि स्वभावतः अशुभः त्रिषडायेशः भवेत् तर्हि असौ अत्यधिकः पापफलप्रदो ज्ञेयः। अत्र त्रिकोणनेतार इति बहुवचनान्तपदेन इदम् अवगन्तुं शक्यते यत् त्रिकोणे पंचम नवम भावयोरेव न प्रत्युत लग्नस्यापि गणना विधीयते, अन्यथा त्रिकोण इति पदं सार्थकं न स्यात्। यदि उपरिलिखितश्लोकं परिशीलयामश्चेत् इदं निश्चप्रचं वक्तुं शक्यते यत् त्रिकोणभावानाम् आधिपत्यं यदि शुभत्वस्य आधानं करोति तर्हि नूनमेव तत्र शुभतायाः कारणीभूताः ते भावाः एव। यतो हि भावभावेशयोः अविनाभावसम्बन्धः, उभयोः एकतरस्य शुभत्वम् अपरस्यापि शुभत्वमेव व्यनक्ति, न तु अशुभत्वम्। इत्थं दशाफलविषये त्रिकोणस्थानानि शुभदानि एवं त्रिषडायस्थानानि अशुभप्रदानि विज्ञेयानि। अर्थात् पापग्रहः अपि त्रिकोणभावेषु शुभफलानि ददति तथा शुभग्रहः अपि त्रिषडायभावेषु अशुभफलानि प्रयच्छन्ति। त्रिकोणेशास्तु सर्वेपि शुभप्रदा एव। इदमपि ध्यातव्यं यत् कोऽपि त्रिकोणेशः केवलं षष्ठभावस्यैव स्वामी भवितुमर्हति, न तु तृतीय एकादश भावयोः। यतो हि षष्ठमुज्झित्वा कोऽपि त्रिकोणेशः त्रिषडायेषोऽपि भवति चेत् तस्य शुभत्वं क्षीयते। वस्तुतः त्रिकोणेशस्य शुभत्वं तु तस्य त्रिषडायेशत्वाभावे एव वर्तते। सम्प्रति एका कुण्डली उपस्थाप्यते। अत्र कर्कलग्नस्य कुण्डली वर्तते। अस्मिन् त्रिकोणेशः प्रथम पंचम नवम भावानां स्वामिनः क्रमशः चन्द्रः मंगलः गुरुश्च भवन्ति। चन्द्रस्तु लग्नेशत्वात् त्रिकोणेशः केन्द्रेशश्च वर्तते। त्रिकोणेशत्वात् अयं चन्द्रः शुभः। पंचमेशः मंगलः नवमेशः गुरुश्च त्रिकोणेशत्वात् शुभौ भवतः। अत्र त्रिषडायेशाः क्रमशः बुधः गुरुः शुक्रश्च सन्ति। एते त्रिषडायेशत्वात् तु अशुभा इति प्रतीयन्ते, किन्तु रविचन्द्रौ हित्वा अन्ये सर्वेपि मंगलादयः द्वयोर्भावयोः स्वामिनः भवन्ति। अतः एतेषां शुभाशुभत्वनिर्धारणं भावद्वयस्याधिपत्येनैव निश्चीयते, यदग्रिमश्लोकेषु स्फुटो भविष्यति। केन्द्रेशवशात् शुभाशुभत्वं यथा पूर्वमुक्तं यत् सूर्यचन्द्रौ हित्वा शेषग्रहाणां राशिद्वये आधिपत्यात् तेषां शुभाशुभत्वनिर्धारणं केवलं त्रिकोणेशवशात् त्रिषडायेशवशाद् वा न प्रत्युत तदितरभावेशवशादपि निश्चीयते। एतदर्थमेव अग्रिमे श्लोके तेषां केन्द्रेशत्ववशात् शुभाशुभत्वं विविच्यते। सम्प्रति केन्द्रेशवशात् नैसर्गिक सौम्य क्रूरग्रहाणां शुभाशुभत्वं प्रोच्यते। के ते नैसर्गिकरूपेण सौम्याः के च क्रूराः इति जिज्ञासायाम् उच्यते। क्षीणेन्द्वर्कमही सुतार्कतनया पापाः बुधैस्तैर्युत इति। अर्थात् क्षीणश्चन्द्रः कृष्णपक्षीय अष्टमीत आरभ्य शुक्लपक्षीय सप्तमी पर्यवसायी। अर्कः सूर्यः, महीसुतः अर्थात् मंगलः, अर्कतनयः अर्थात् शनिः, एतैः सह युतः बुधश्च इत्येते क्रूरसंज्ञकाः कथ्यन्ते। एवं अवशिष्टाः गुरु शुक्र सबलचन्द्राः एतैः सह युतः बुधश्च सौम्या उच्यन्ते। एतेषां सौम्य क्रूरग्रहाणां शुभाशुभत्वम् एवमब्रवीत् ग्रन्थकारः। न दिशन्ति शुभं नृणां सौम्या केन्द्राधिपा यदि क्रूराश्चेदशुभं ह्येते प्रबलाश्चोत्तरोत्तरम् इति। यदि सौम्या अर्थात उपर्युक्ताः गुरुवादयः ग्रहाः केन्द्राधिपाः अर्थात लग्नादि केन्द्रेशानां स्वामिनः तर्हि नृणां जातकानां कृते शुभं शुभफलं न दिशन्ति न कथ्यन्ते। चेत् क्रूराः क्षीणेन्द्वादयः केन्द्राधिपाः तर्हि अशुभं न दिशन्ति।
अथ च एते त्रिकोणेशादयः हि अर्थात् निश्चयेन उत्तरोत्तरं प्रबलाः भवन्ति। अर्थात् त्रिकोणेशात् तृषडायेशः, तृषडायेशात् केन्द्रेशः बली भवति। स्वयं ग्रन्थकारः अस्मिन्नेव पाठे अग्रे वक्ति यत् कुजस्य कर्मनेतृत्व प्रयुक्ता शुभकारिता त्रिकोणस्यापि नेतृत्वे न कर्मेशत्वमात्रतः इति। उदाहरणार्थं यद्यपि मंगलः क्रूरग्रहः तथापि कर्कलग्ने अयं केन्द्रेशः दशमेशः त्रिकोणेशश्च अर्थात् पंचमेशः भूत्वा शुभो वर्तते। अत्र मंगलस्य शुभत्वं केवलं केन्द्रेशवशान्न अपि तु त्रिकोणेशत्वात् अस्ति। एवमेव लग्नं यत् केन्द्रत्रिकोणयोरादिमं तस्य स्वामी लग्नस्य केन्द्रस्य अधिपो भूत्वा न अपि तु त्रिकोणेशः सन् शुभो भवति। एवं सैव लग्नेशः तृषडायो भूत्वा अशुभो भवति। यथा वृश्चिकलग्नस्य कुण्डल्यां लग्नेशः मंगलः षष्ठेषोऽपि अस्ति, अतः शुभो नास्ति। यदि कोऽपि ग्रहः लग्नेशः सन् इतरकेन्द्रस्य स्वामी अपि भवति तर्हि असौ शुभः एव भाव्यः। यथा मिथुनलग्ने बुधः लग्नेशः सन् चतुर्थेषोऽपि वर्तते, एवमेव कन्यालग्नेऽपि बुधः लग्नेशो भूत्वा दशमेषोऽपि अस्ति। उभयोः मिथुनकन्यालग्नयोः बुधः लग्नाधिपवशात् त्रिकोणेशः तथा क्रमशः चतुर्थ दशमभावयोरधिपवशात् केन्द्रेशोऽस्ति, अतः उभयत्र बुधः शुभः एव। एवमेव धनुमीनलग्नयोः गुरुः शुभो भवति। लग्नेशं विहाय कोऽपि अन्यः ग्रहः यदि केन्द्रत्रिकोणयोः स्वामी भवति तर्हि सोऽपि शुभः एव भवति। यथा सिंहलग्ने मंगलः चतुर्थस्य केन्द्रेशस्य नवमस्य त्रिकोणस्य च अधिपो भूत्वा शुभप्रदो भवति। रविचन्द्रौ यदि लग्नेशौ स्यातां तर्हि तौ शुभौ भवतः, यतो हि लग्नेशः सन्तौ तौ त्रिकोणेशावपि भवेताम्। किन्तु यदि तौ लग्नेतरभावानां चतुर्थ सप्तम दशमानां स्वामिनौ स्यातां तर्हि तौ न शुभौ भवेतां न तु अशुभावे। इत्थम् इदं वक्तुं शक्यते यत् केन्द्रस्थानानां स्वयं शुभाशुभत्व प्रकृतिर्न भवति। प्रबलाश्चोत्तरोत्तरम् इत्यस्य त्रिकोणेशात् तृषडायेशः, तृषडायेशात् केन्द्रेशः बली भवति इति तु सामान्यः अर्थः। विशिष्टः अर्थस्तु एवमस्ति यत् त्रिकोणान्तर्गतेऽपि लग्नात् पंचमः, पंचमात् नवमः अधिकशुभदः ज्ञेयः। एवमेव तृतीयात् षष्ठेशः, षष्ठेशात् एकादशेशः बली भवति। तथैव लग्नेशात् चतुर्थेशः, चतुर्थेशात् सप्तमेशः, सप्तमेशात् दशमेशः बलवान् भवति। उदाहरणार्थं वृश्चिकलग्नस्य कुण्डल्यां तृतीयेशः चतुर्थेशश्च शनिः यद्यपि पापी अस्ति तथापि अयं कर्कलग्नस्य कुण्डल्यां चतुर्थैकादशयोः स्वामिनः शुक्रस्य अपेक्षया न्यून एव पापी भवति। यद्यपि तृषडायेशत्वात् उभावपि शनिशुक्रौ पापिनौ स्तः, किन्तु प्रबलाश्चोत्तरोत्तरमिति नियमेन तृतीयेशत्वापेक्षया एकादशेशत्वस्य बलवत्तरत्वात् शनेः अपेक्षया शुक्रस्य पापत्वमेव अधिकं स्वीक्रियते। इत्थं चतुर्थपञ्चमभावयोः अधिपतेरपेक्षया दशमपञ्चमभावेशः तथा तस्मादपि दशमनवमशयोः अधिपः बलवत्तरः भवति। द्वितीयद्वादशेशयोः शुभाशुभत्वं। लग्नात् द्वितीयद्वादशभावयोरधिपस्य स्वामिनः शुभाशुभत्वं कथं निर्धार्यते इति जिज्ञासायां ग्रन्थकारः वक्ति यत् लग्नाद्व्ययद्वितीयेषौ परेषां साहचर्यतः स्थानान्तरानुगुण्येन भवतः फलदायकौ इति। लग्नात् अर्थात् लग्नस्थानात् व्ययद्वितीयेषौ व्ययेशः द्वितीयेशश्च व्ययः द्वादशः भावः तस्य स्वामी एवं द्वितीय भावस्य अधिपः एतौ द्वौ परेषाम् इतरभावेशानां ग्रहाणां साहचर्यतः सम्बन्धात् एवं स्थानान्तरानुगुण्येन यत् स्थानान्तरं विचारणीयं द्वितीयम् उत द्वादश भावम् अतिरिच्य स्वेतरराशियुतभावं तदनुगुणेन शुभाशुभत्वेन फलदायकौ फलप्रदौ भवतः। अर्थात् द्वितीय द्वादशभावयोः स्वामिनौ यदि शुभग्रहैः संयोगादिसम्बन्धं कुर्वतः तर्हि शुभौ, अन्यथा तद्विपरीते सति विपरीतं फलं वक्तव्यं तयोः। एवमेव एतौ द्वितीयद्वादशेषौ मित्रग्रहस्य क्षेत्रे राशौ भावे वा भूत्वा शुभौ एवं शत्रुग्रहस्य क्षेत्रे अशुभौ भवतः। अनेन इदं स्पष्टं भवति यत् द्वितीयव्ययेषौ स्वयं शुभौ अशुभौ वा न भवतः, अपि तु इतरग्रहाणां साहचर्यवशात् स्थानान्तरानुगुण्येन वा शुभाशुभौ भवतः। सम्प्रति प्रश्नमुदेति किमिदं साहचर्यं किञ्च स्थानान्तरमिति। आदौ साहचर्यविषये चर्चा क्रियते। सहयोश्चलनं चरणम् आचरणं वा साहचर्यमिति। इत्थम् अनेन पदेन द्वयोः बोधः सञ्जायते ययोः मिथः तत्साहचर्यं भाव्यम्। अत्र प्रतिपित्सा यत् किं द्वयोः परस्परं युतिः साहचर्यम् उत किमपि भिन्नं। वस्तुतः साहचर्ये युतेः अन्तर्भावः कर्तुं शक्यते न तु अन्यथा। युतौ पृथकत्वं नास्ति,
उभयोरेकत्रैव स्थितिर्भवति, किन्तु साहचर्ये उभयोः सम्पृक्त असम्पृक्तयोः स्थितिर्भवितुमर्हति। ज्योतिषदृशा एकस्मिन्नेव भावे राशौ वा द्वयोः ग्रहयोः स्थितिः युतिः एवं कस्यचित् ग्रहस्य अर्थात भावेशस्य तद्भावमुज्झित्वा अपरत्र अन्यग्रहस्य राशौ स्थितिरेव साहचर्यम् इति कथ्यते। इत्थं परेषां साहचर्यम् इति प्रसङ्गेऽस्मिन् द्वितीयेशस्य द्वितीयभावम् एवं द्वादशेशस्य द्वादशं भावं हित्वा इतरग्रहराशौ इतरभावे वा शुभाशुभग्रहराशिषु त्रिकोणादिभावेषु वा स्थितिरेव साहचर्यम् इति। स्थानान्तरानुगुण्यम् इत्यस्य अर्थोऽस्ति यत् द्वितीयेशस्य व्ययेशस्य द्वादशेशस्य वा यः अपरराशिः सः यस्मिन् भावे वर्तते तद्भावानुगुणमेव शुभाशुभत्वम्। अर्थात यदि अपरो भावः शुभः तर्हि शुभः एवं अशुभश्चेत् अशुभो ज्ञेयः। यथा मिथुनलग्नस्य कुण्डल्यां शुक्रः व्ययेशः द्वादशेशः सन् पञ्चमेशश्च भवति। यतो हि व्ययस्थानं वृषम् अपहाय तस्य अपरो राशिः पञ्चमे अर्थात् त्रिकोणे वर्तते, अतः शुक्रः अत्र शुभः ज्ञेयः। अथ च मेषलग्ने सति द्वितीयेशः शुक्रः सप्तमभावस्य अधिपतिर्भवति। अत्रापि स्थानान्तरानुगुण्येन द्वितीयं हित्वा सप्तमवशादेव शुक्रस्य शुभाशुभत्वं निर्धार्यते। यतो हि सप्तमेशः केन्द्रेशः सन् पूर्ववर्णितकेन्द्राधिपत्यनियमवशात् शुक्रः अशुभः गण्यते, अतः अत्रापि शुक्रः अशुभः एव चिन्त्यः। रविचन्द्रयोः राश्यैकाधिपत्यात् तयोः व्ययद्वितीयेशयोः सत्योः शुभाशुभत्वं कथं विचार्यते इति शङ्का मनसि जायते। यथा कन्यालग्नकुण्डल्योः सूर्यः क्रमशः द्वितीयेशः एवं द्वादशेशः, तथा मिथुनसिंहलग्नकुण्डल्योः चन्द्रः क्रमशः द्वितीयेशः व्ययेशः च भवति। तदर्थमुच्यते यत् यदि तौ व्ययेशौ द्वितीयेशौ वा भूत्वा तत्रैव तिष्ठतः तर्हि तौ समौ भवतः, किन्तु यदि तौ व्ययधनभावं हित्वा अन्यत्र तिष्ठतः अथवा अन्येन सह युतिदृष्ट्यादिसम्बन्धं कुरुतः तर्हि साहचर्यतः अर्थात् तद्भाववशात् शुभाशुभग्रहस्य राशिवशाद् वा शुभौ अशुभौ वा भवतः। अष्टमेशस्य शुभाशुभत्वम्। अष्टमः भावः आयुर्भावः। अस्मात् भावात् आयुषः विचारः क्रियते। अस्य अपरसंज्ञा रन्ध्र इत्यप्यस्ति। रन्ध्रम् अर्थात् छिद्रं। छिद्रादेव गमनागमनं सम्पद्यते। आयुः तच्छिद्रं यस्मात् संसारे गमनागमनं सम्भवति। अतः रन्ध्रं छिद्रं वा अष्टमभावस्य अन्वर्थनाम संज्ञा। अत्र मनसि शङ्का जागर्ति यत् यस्मात् भावात् अतिमहत्त्वपूर्णविषयस्य आयुषः विचारो भवति सः कथम् अशुभः इति कथ्यते। वस्तुतः अत्र कारणं वर्तते तस्य भाग्यव्ययाधिपत्यम्। अर्थात भाग्यस्य विचारः येन भावेन क्रियते सः नवमः। तस्मात् नवमात् द्वादशे व्यये यः भावस्तिष्ठति सोऽष्टमः। इत्थं भाग्यस्य साक्षात् व्ययकारकत्वेन अयम् अष्टमो भावः अशुभत्वेन परिगण्यते। तर्हि पुनः प्रश्नः उदेति यत् अष्टमभावस्य अशुभत्वात् अष्टमेशः किं सदा अशुभो भवति अथवा कदाचित् शुभोऽपि भवति इत्येतत् सर्वमत्र विस्तरेण विचार्यते। भाग्यव्ययाधिपत्येन रन्ध्रेषु न शुभप्रदः स एव शुभसन्धाता लग्नाधीशोऽपि चेत् स्वयं न रन्ध्रेशत्वदोषस्तु सूर्याचन्द्रमसोर्भवेत् इति। रन्ध्रेशः अष्टमेशः। भाग्यव्ययाधिपत्येन भाग्यभावस्य व्ययस्थानम् अष्टमभावः तस्य अधिपतिः भूत्वा यः ग्रहः न शुभप्रदः सः शुभफलं न यच्छति। किन्तु यदि स एव अष्टमेशः लग्नाधीशोऽपि अष्टमेशस्य अधिपः सन् लग्नस्यापि अधिपो भवति चेत् तर्हि स्वयम् अष्टमेशः शुभसन्धाता शुभप्रदो भवति। किन्तु रन्ध्रेशत्वदोषस्तु रन्ध्रभावस्य अष्टमभावस्य आधिपत्यात् यः दोषः अशुभत्वरूपः भवति सः सूर्याचन्द्रमसोः रविचन्द्रयोः न भवेत् न चिन्तनीयः। यदि अष्टमेशः लग्नेषोऽपि भवति तर्हि शुभो भवति। यथा क्रमशः मेषलग्ने मङ्गलः एवं तुलालग्ने शुक्रः लग्नेशः अष्टमेशश्च वर्तते, अतः उभौ शुभौ भवतः। किन्तु वृषलग्ने गुरुः अष्टमेशः एकादशेशश्च, अतः असौ अशुभप्रदः। श्लोकोक्तः अपि इति शब्दः अत्र विशिष्य चिन्तनीयः। पंडित सीताराम झा मते अपि इति शब्दः स्पष्टयति यत् प्रबलाश्चोत्तरोत्तरम् इति नियमेन त्रिकोणेशापेक्षया निर्बलः लग्नेशोऽपि अष्टमेशस्य दोषम् अशुभं वा अपनेतुं शक्नोति।
किंच यदि त्रिकोणेशः अष्टमेशेन सह सम्बन्धं कुर्यात् तर्हि नूनमेव रन्ध्रेशस्य दोषम् अशुभत्वं दूरीकुर्यात्। किन्तु विनायकशास्त्री मते लग्नेशस्य गणना उभयोः केन्द्रत्रिकोणेशयोर्भवति, येन अयं प्रकृत्या योगकारकः तयोः शुभतरश्च। अतः अत्र अपि इति शब्दः इदं प्रकटयति यत् लग्नेशं हित्वा न कोऽपि अन्यः केन्द्रेशः त्रिकोणेशो वा अष्टमेशेन सह सम्बन्धं विधाय तस्मिन् शुभत्वम् आदधाति। अनेन इदमपि स्फुटो भवति यत् त्रिषडायेन सह सम्बन्धं कृत्वा तु अष्टमेशः निश्चयेन अशुभप्रदो भवति। अत्र इदमपि ज्ञेयं यत् लग्न अष्टमभावयोः अधिपतिर्भूत्वा यदि अष्टमेशः स्वगृहे अर्थात् लग्ने अथवा अष्टमे एव भवति तर्हि तु अधिकः शुभो भवति, नो चेत् अन्यत्र अन्यभावेषु स्थितो भूत्वा तु अष्टमेशः तद्भावस्य हानिमेव जनयेत्। वस्तुतः लग्नाधिपत्यं विना केवलम् अष्टमेशः स्वगृहम् उज्झित्वा अन्यत्र तद्भावनाशक एव विज्ञेयः। अथ च स्वगृहात् इतरस्थः अष्टमेशः केन्द्रस्थः सन् यदि त्रिकोणेशेन सह सम्बन्धं विदधाति तर्हि अयं योगकारकः न भवति, अपितु अष्टमेशः लग्नस्य स्वामी भूत्वा त्रिकोणेशेन सह सम्बन्धं स्थापयेत् तर्हि अयं योगकारकोऽवबोध्यः। तत्रापि एतादृशः अष्टमेशः यदि स्वगृहगतः स्यात् तर्हि योगकारकत्वं दृढयति। अत्र मनसि शङ्का जागर्ति यत् यदि भाग्यव्ययाधिपत्येन अष्टमेशः अशुभः तर्हि तु धनभावस्य व्ययाधिपो भूत्वा लग्नेशोऽपि अशुभो भवितुमर्हति इति। अथ च एवं क्रमेण तु सर्वेऽपि भावेशाः स्वभावानां तत्तदग्रिमभावस्य व्ययस्थाने स्थितत्वात् अशुभाभिभाव्याः। अत्र समाधत्ते यत् समेषां व्ययानामपेक्षया भाग्यस्य व्ययः अधिकं कष्टं जनयति। अथ च सर्वेऽपि व्ययाः न अशुभप्रदाः ज्ञेयाः। यथा लग्नेशः यद्यपि धनस्य व्ययाधिपो भवति किन्तु असौ न अशुभः, यतो हि धनं तु शरीरस्यैव रक्षणाय पोषणाय च भवति। अतः तादृशः व्ययः अशुभः न अपितु शुभः एव। द्वितीयेशः तृतीयस्य अर्थात् पराक्रमस्य सहजस्य आयुषः वा व्ययस्थाने स्थितत्वात् अशुभः ज्ञेयः। तृतीयेशः चतुर्थभावस्य सुखस्थानस्य मातृभावस्य व्याधीशो भूत्वा अशुभोऽवबोध्यः। चतुर्थेशः पंचमभावस्य विद्यास्थानस्य व्ययेशो भवति। अत्र यदि शुभग्रहः चतुर्थेशः सन् विद्यायाः व्ययकारको भवति तर्हि अशुभः अनुचितो वा, एवं यदि चतुर्थेशः अशुभग्रहो भूत्वा विद्यायाः व्ययकारको भवति तर्हि शुभः उचितो वा कथनीयः। पंचमेशः षष्ठस्थानस्य व्ययेशो भूत्वा शत्रोः व्ययं करोति, अतः शुभः एव वक्तव्यः। षष्ठेशः सप्तमस्थानस्य व्ययेशो भूत्वा स्त्रियाः व्ययं हानिं वा करोति, अतः अशुभो विज्ञेयः। सप्तमेशः अष्टमस्थानस्य व्ययेशो भूत्वा आयुषः व्ययं हानिं वा करोति, अतः सप्तमः मारकत्वेन अभिधीयते। अष्टमेशः नवमस्थानस्य व्ययेशो भूत्वा भाग्यस्य व्ययं हानिं वा करोति, अतः अयम् अशुभतमः इति कथ्यते। नवमेशः दशमस्थानस्य व्ययेशो भूत्वा कर्मणः व्ययं करोति। वस्तुतः भाग्यं तु तत् फलं यत् कर्मणा अवाप्यते। एवमपि वक्तुं शक्यते यत् फलावाप्त्यैव अर्थात् भाग्येनैव कर्माणि क्षीयन्ते। संपूर्ण कर्मणां क्षयस्तु अपवर्गप्राप्तिमार्गम् उद्घाटयति, अतः अयं शुभतमः इति कथ्यते। दशमेशः एकादशस्थानस्य व्ययेशो भूत्वा आयस्य लाभस्य वा व्ययं हानिं वा करोति। अत्र यदि शुभग्रहः दशमेशः सन् लाभस्य व्ययकारको भवति तर्हि शुभः उचितः वा, एवं यदि दशमेशः अशुभग्रहो भूत्वा लाभस्य व्ययकारको भवति तर्हि अशुभः अनुचितो वा कथनीयः। एकादशेशः व्ययस्थानस्य व्ययेशो भूत्वा न केवलं व्ययस्य अपितु मोक्षस्यापि हानिं करोति, अतः अशुभः एव वक्तव्यः। द्वादशेशः लग्नस्थानस्य व्ययेशो भूत्वा शरीरस्य हानिं करोति, अतः अशुभः एव वक्तव्यः। अनेन प्रबलाश्चोत्तरोत्तरम् इति नियमोऽपि सयुक्तिकं निगदितुं शक्यते। यथा धनस्य व्ययापेक्षया रोगस्य व्ययीकरणं नाशः अधिकं महत्त्वाधायी बलापेक्षी, अतः लग्नेशस्यापेक्षया पंचमेशः बलवत्तरः, किंच शत्रुनाशापेक्षया कर्मणः नाशः कर्मबन्धनान् मुक्तिः क्लिष्टतमं तपस्साध्यञ्च, अतः नवमेशः पंचमेशापेक्षया बलवत्तरः। इत्थं प्रबलाश्चोत्तरोत्तरमिति नियमेन लग्नेशात् बली पंचमेशः तथा पंचमेशापेक्षया नवमेशः प्रबलः इति सिद्ध्यति। एवमेव सामान्यसुखस्य व्ययापेक्षया स्त्रीसुखस्य व्ययः समधिकतरकष्टं जनयति, किंच तदपेक्षया व्ययस्य व्ययः सर्वातिशयकष्टप्रदः, यतो हि व्यये प्रतिबन्धिते सति भोजनाच्छादनमपि अवरुध्यति। निष्कर्षतः तृतीयेशापेक्षया षष्ठेशः तथा षष्ठेशापेक्षया एकादशेशः प्रबलः अवगन्तव्यः।
अथ च द्वितीयेषापेक्षया द्वादशेषः द्वादशेषाच्च अष्टमेषः सबलः यतो हि तृतीय भावगत पराक्रमस्य व्ययापेक्षया लग्नस्य शरीरस्य व्ययः अधिकं हानिं जनयति एवं च शारीरिक हानेरपेक्षया भाग्यस्य व्ययः अरिष्टतमः सर्वात्मना संतापदायकश्च इति कथ्यते। श्लोके तयोः अशुभत्वं निराकृतं न तु शुभत्वस्य आधानं कृतम्। अथ च यद्यपि ग्रन्थकारेण अभाषि यत् रविचन्द्राभ्याम् अष्टमेषत्वं न दोषप्रदं तथापि मन्दतरदोषस्तु भवत्येव यतो हि तयोः सूर्यचन्द्रयोः अन्यतरस्य अष्टमेषे सति तद्दशायां भाग्यहानिस्तु भवत्येव इति अनुभवसिद्धः। अतः इदमेव वक्तुं शक्यते यत् यदि एतयोः अन्यतरः अष्टमेषु भूत्वा स्वगृही भवेत् तर्हि सः अष्टमेषत्वदोषेण रहितो भवेत्। किन्तु इदमपि अवगन्तव्यं यत् अष्टमेषु भूत्वा यदि एतौ अशुभौ न भवतः तर्हि शुभप्रदौ अपि न विभाव्यौ। विषयसङ्ग्रहः। कोऽपि ग्रहः यदि त्रिकोणस्य अर्थात् लग्न पंचम नवम भावेषु अन्यतमस्य स्वामी भवति तर्हि शुभफलानि प्रददाति अर्थात् त्रिकोणेशः शुभः ज्ञेयः। यदि कोऽपि ग्रहः त्रिषडाय भावेषु अन्यतमस्य स्वामी भवति तर्हि अशुभफलानि प्रददाति अर्थात् त्रिषडायेषाः अशुभप्रदाः। यद्यपि त्रिषडाय भावाः अशुभाः तथापि एतेषां स्वामिनः भवन्ति तर्हि ते न अशुभप्रदाः। एतदतिरिच्य शुभग्रहाः केन्द्रेषु भूत्वा शुभफलं न प्रयच्छन्ति। एवं पापग्रहाः केन्द्राधिपतिः भूत्वा स्वकीयम् अशुभफलं न प्रयच्छन्ति। प्रबलाश्चोत्तरोत्तरमिति नियमेन त्रिकोणेशात् त्रिषडायेशः एवं त्रिषडायेशात् केन्द्रेशः बली भवति। तत्रापि त्रिकोणेशेषु अपि लग्नापेक्षया पंचमभावः एवं तस्मात् नवमभावः बलवत्तमः। त्रिषडायेषु तृतीयात् षष्ठः षष्ठात् एकादशः भावः बलवत्तमः। एवं केन्द्रेशेषु लग्नात् चतुर्थभावः चतुर्थात् सप्तमः भावः एवं सप्तमात् दशमभावः बलवत्तमः भवति। द्वितीयद्वादशेषौ अर्थात् द्वितीयद्वादशभावयोः स्वामिनौ साहचर्यवशात् स्थानान्तरानुगुण्यवशाच्च शुभाशुभत्वं जनयतः अर्थात् द्वितीयं द्वादशं भावं वा उज्झित्वा द्वितीयेशः द्वादशेशः वा अन्यस्य यस्य भावस्य स्वामी भवति तस्य भावस्य स्वामी भूत्वा एव शुभाशुभत्वं जनयति इति शम्। धन्यवादः।